पुरुषं ध्यातमग्रतः तेन देवाय यजन्त साध्यात्मये तस्माद्वायरजायः नाभ्यासीदन्तरिक्षं तेऽस्नोद्यो समवर्तत पद्भ्यां भूमिति सहस्रोत्रात् तदा लोकागुम् अकल्पयन् वेदामेतं पुरुषं महान्तम् आदित्यवर्णन्तुभावे नामानि कृत्वा भीमसमेदास्ते अपूर्वादेवीनां देश्य तदेवं विद्वानमृते भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयं न देवाः तानि धर्माणि प्रथमान्यासन् तेनाकं महिमानः स्वजन्ते तत्र पूर्वे साध्यासन्त देवाः सम्भूतपृथिव्येरसाच्च विश्वकर्मणः तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णम् ओम अनंताय नमः। ओम वासुकये नमः। ओम शेषाय नमः। ओम कंबलाय नमः। ओम शंखपालाय नमः। ओम धार्तराष्ट्राय नमः। ओम तक्षकाय नमः। ओम कालीयाय नमः। ओम श्री सुब्रह्मण्य स्वामिने नमः। नानाविध परिमलपत्र पुष्पाणि पूजां समर्पयामि धूपम् नानागन्धैः यतः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साक्षात् दीपं दर्शयामि लक्ष्मीराष्ट्रस्य मुखे तया मासपुंसुरामि हिरण्यपात्रं पूर्णं ददाति एकधा ब्रह्मण उपहरति एकदैव यजमान आयुस्तेजो ददाति आनन्दकर्पूर नीराजनं दर्शयामि नीराजनानन्तरे शुद्ध आचमनीयं समर्पयामि सुब्रह्मण्येश्वर स्वामिकी सुब्रह्मण्याय नमः అందరూ హారతి ఇస్తారు అందరూ దగ్గరికి వస్తారు అందరూ దర్శనం చేసుకోండి హారతికి तपसा सजोषाः अभिमन्यो तपसस्तवेयान् तपसा यजा विजहि शत्रून् अमित्रः वृत्रः दस्यः च विश्वावसोऽन्यापरात्पन्नः त्वमिमन्या विभूत्योजास्त्वयम्भोद्भावो अभिमातिशाः विधानाः वदस्योन्नृतपोऽध्यापेः अभिप्रेः दक्षिणतो भवामेतानि जङ्गनावभूमि योमिद शरणन्मध्वोऽग्रमुदा उपांशं प्रथमापि भावा त्वया मन्यो शरदमार्जन्तो हर्षमानशोदृशदामरत्वः दिग्मेश वायुधा संजुषान अभिप्रयन्तो नरो रूपाः अग्निर्वमन्योत्सहः स्वसेनानीर्नः सहुरे होतयेति हत्वा यशत्रून् विभजस्व वेद ओजो विमानो विमृधो अनुदस्व शाङ्गं गुग्गलोपेतं सुगन्धं सुमनोहरं विलेपनं सरश्रेष्ठं वैश्यर्थं प्रतिगृह्यतां धूपमाग्लक्ष्मीराष्ट्रस्य या मुखे तया मासं सृजामसि हिरण्यपात्रं मधो पूर्णं दधाति मधव्योषाणीति एकधा ब्रह्मण उपहरति एकधैव यजमान आयुस्तेजो दधाति आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरे शुद्ध आचमनीयं समर्पयामि जय बोलो श्रीभं शरवणजनितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं गुहममलगुणं रुद्रतेजं स्वरूपं सेनान्यं तारकघ्नं गुरुमचलमतिं कार्तिकेयं षडान्यं सुब्रह्मण्यं मयूरध्वज रथसहितं
దేవదేవం మహాదేవం నమామి. సర్పరూప సుబ్రహ్మణ్య స్వామి దేవత నమో నమః. ప్రార్థన నమస్కారాన్ సమర్పయామి. క్షమాపణ నమస్కారం.